मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं भवन्तः पूर्वस्मिन् पाठे वैयाकरणसिद्धान्तकौमुदी ग्रन्थस्य तत्रत्य मङ्गलाचरणस्य अभिप्रायं तत्रत्यं रहस्यं भवन्तौ ज्ञातवन्तौ इति मन्ये अहम्। समीचीनं वा? तत्र सर्वत्र मङ्गलाचरणशब्दस्य को अर्थः, एवं किमर्थं सर्वत्र शास्त्रस्य आदौ मङ्गलाचरणं लिखन्ति विद्वांसः इति, किञ्च अस्य शास्त्रस्य अनुबन्धचतुष्टयं किं, मङ्गलाचरणानन्तरं इदानीं पाणिनिव्याकरणस्य स्तम्भभूतानि पिल्लर् इति कथ्यते खलु, स्तम्भभूतानि ऐवुण् इत्यादि सूत्राणि वर्तन्ते। इदानीं तानि अवलम्ब्य किञ्चित् ज्ञानं तत्रत्य रहस्यम् अपि उद्घाटयामि। वस्तुतः व्याकरण अर्थात पाणिनीयव्याकरणे ऐवुण् इत्यादीनि 14 सूत्राणि व्याकरणस्य अमूल्यानि रत्नानि सन्ति। एतानि अत्र पाणिनेः ईदृशी सूक्ष्मेक्षिका प्रवर्तिता विद्यते यत् तन्महिम्ना एव अन्ये प्रायः पूर्ववैयाकरणाचार्याः अप्रसिद्धाः एव अभवन्। अर्थात् तादृश सूक्ष्मेक्षिका प्रवर्तिता विद्यते महर्षि पाणिनेः। अत्र सर्वत्र सूत्रेषु वर्णानाम् एतादृशः सन्निवेशः कृतः अस्ति यत् तत्र वर्णेनापि अनर्थकेन न भवितव्यम् इति। अनर्थकवर्णः एव न भवति, सर्वे वर्णाः अपि सार्थकाः एव। तत्र 41 प्रत्याहारान् अणादीन् स्वीकृत्य, अर्थात् एतानि 14 सूत्राणि सन्ति खलु, तेन तैः सूत्रजालैः 41 प्रत्याहारान् अर्थात् अणादीन् स्वीकृत्य प्रायः 4000 सूत्राणि रचयामास महर्षि पाणिनिः। 4000 सूत्रं, तत्र वृद्धिरादैच् इति आरभ्य अ इति पर्यन्तं सर्वाणि सूत्राणि सन्ति। तत्र 14,000 सूत्राणि एतान् अर्थात् अणादीन् स्वीकृत्य एव रचितवान्। तथा च एतेषां सूत्राणां महिमा कीदृशी वर्तते इति अवगन्तुं शक्यते अस्माभिः। एवं खलु, अवगतं वा? तत्र इमानि 14 सूत्राणि श्रुतिरूपाणि भवन्ति इति वैयाकरणाः मन्यन्ते। अपि च भवन्तौ अपि ज्ञास्यतः, उत्तरत्र अनुपदमेव ज्ञास्यतः भवन्तौ अपि। कुतः? इदानीम् अहं व्याख्यानं करोमि, तदा भवद्भिः अपि ज्ञायते एतानि 14 सूत्राणि श्रुतिरूपाणि इति। तत्र प्रथमतः माहेश्वरसूत्राणां स्वरूपं प्रदर्श्यते भट्टोजिदीक्षितमहोदयैः। ऐवुण् ऋळ् ऋक् ये ओङ् ऐ औच् हयवरट् लण् ञमगणनं जभै गढदश् जबगडदश् कफ चटत चटतौ कपै शशसर् हल् इति माहेश्वराणि सूत्राणि
अनादिसंज्ञार्थानि इति। एवं महेश्वरात् आगतानि अर्थात प्राप्तानि माहेश्वराणि इति कथ्यन्ते। इदानीम् इदं विचार्यते अत्र येषां कुतः उद्भवः, किमर्थं वा इमानि सूत्राणि माहेश्वराणि इति कथितानि इति प्रश्नः। तत्र एवं समाधानं वक्तुं शक्नुमः। एवं हि श्रूयते काचन कथा। महर्षिः पाणिनिः व्याकरणविद्याम् अधिगन्तुं तपश्चकार रुद्रं प्रति। भगवान् महेश्वरः तपसा प्रसन्नः सन् नवपञ्चवारं डक्कां ननाद इति। नवपञ्चवारं, तदपि कदा? नृत्तावसानकाले इति। तत्र एवमेव काचन कारिका अपि श्रूयते, काचन कारिका अपि वर्तते, नन्दिकेश्वरकारिका इति तस्य नाम। तत्र वक्ति नृत्तावसाने नटराजराजो ननादडक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम् इति। अत्र नृत्तावसाने तावत् नृत्तस्य अवसानकाले तावत् डक्कां नवपञ्चवारं, 9+5 इत्युक्ते 14 इत्यर्थः। तथा च नवपञ्चवारं डक्काम् इत्युक्ते डमरुग इति कथयति खलु, तत् ननाद, तस्य नादं कृतवान् तदा। तेन च पाणिनिः मुनिः 14 सूत्राणि, अर्थात एकदा यदि डक्कस्य नादं कृतवान् तदा ऐवुण् इति अधिगतवान्। एवमेव द्वितीयवारं यदा डक्कस्य नादं कृतवान् तदा ऋक् इति। एवमेव 14 सूत्राणि आगतानि। एवञ्च महेश्वरप्रसादात् लब्धानि इमानि सूत्राणि इति कृत्वा माहेश्वराणि सूत्राणि इति कथयन्ति। अवगतं वा? एषा 14 सूत्री एवं आनुपूर्विका श्रुतिः एव विद्यते। सैव श्रुतिः महेश्वरप्रसादात् भगवता पाणिनिना लब्धा इति पारम्पर्येण वैयाकरणैः स्मर्यमाणा इयं 14 सूत्री इति कथयन्ति। एवमेव पाणिनिमहर्षिः अपि तस्य महेश्वरात् आगतानि इमानि सूत्राणि आम्नाय अर्थात आम्नाय इत्युक्ते वेदः इत्यर्थः। वेदतुल्यानि इति एतानि सूत्राणि इति सः एव वक्ति। कुत्र? पाणिनीयशिक्षा इति ग्रन्थः वर्तते, तत्र आरम्भे तावत् स वक्ति येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात्। येन अक्षरसमाम्नायं 14 सूत्रजालं नाम तदेव अक्षरसमाम्नायम् इत्यपि कथ्यते। तस्य नामान्तरं विद्यते अक्षरसमाम्नायम् इति। तथा च आम्नायः इत्युक्ते वेदः एव खलु अर्थः। आम्नाय कोशादिषु अमरकोशे तावत् श्रुतिस्त्री वेद आम्नाय इति वर्तते। तथा च आम्नाय इत्यस्य वेदः इत्यर्थः। येन अक्षरसमाम्नायम् अधिगम्य महेश्वरात्। महेश्वरात् अक्षरसमाम्नायम् अर्थात् वेदतुल्यानि 14 सूत्राणि अधिगम्य कृत्सं व्याकरणं प्रोक्तं। व्याकरणशास्त्रं सम्पूर्णम् अपि पाणिनिमहर्षिणा प्रोक्तं वर्तते। तादृशपाणिनिमहर्षये नमामि इति, तस्मै पाणिनये नमः इति कथ्यते। तथा च अस्य माहेश्वरसूत्राणां वेदतुल्यत्वम् अपि वर्तते इति कृत्वा तस्य वेदत्वम् अपि अङ्गीक्रियते वैयाकरणैः इति।
येषां माहेश्वरसूत्राणां नामान्तराण्यपि सन्ति। महेश्वरप्रसादात् महर्षिणा पाणिनिना प्राप्तानि इति माहेश्वरसूत्राणि इति कथ्यन्ते। एवं वर्णसमाम्नायः इत्यपि, एवं वर्णाम्नायः इत्यपि कथ्यते। एवं रीत्या तत्र कथयन्ति। परन्तु अत्र अयं प्रश्नः उदेति। अयं प्रश्नः कः इत्युक्ते सूत्राणि षट्प्रकारकाणि भवन्ति। सूत्राणि षट्प्रकारकाणि भवन्ति सूत्राणि। तत्र कानिचित् परिभाषारूपाणि, कतिचन च विधिरूपाणि, कानिचित् पुनः नियामकानि, अतिदेशात्मकानि, एवं अधिकाररूपाणि इति षड्विधानि सूत्राणि सन्ति। षड्विधानि सूत्राणि। तत्र काचन कारिका अपि वर्तते। संज्ञा च परिभाषा च विधिः नियम एव च अतिदेशो अधिकारश्च षड्विधं सूत्रमुच्यते इति। संज्ञा च परिभाषा च विधिः नियमः एव च अतिदेशः अधिकारः इति। तथा च येन, यद्यपि अहं एतस्य श्लोकस्य व्याख्यानं न करोमि, संक्षेपेण अस्य व्याख्यानं करोमि। कुतः इत्युक्ते एतादृशानि सूत्राणि, का संज्ञासूत्रं, किं संज्ञासूत्रं, किं वा परिभाषासूत्रम् इत्यादि अग्रे पाठे एव आगच्छति। तत्रैव तस्य व्याख्यानमपि करोमि। इदानीं संक्षेपेण वदामि। तत्र येन सूत्रेण संज्ञा निर्दिश्यते तत् संज्ञासूत्रम् इति कथ्यते। इदम् एकविधं सूत्रं। द्वितीयं वर्तते परिभाषासूत्रमिति। परिभाषासूत्रं नाम अनियमे नियमकारकं सूत्रं भवति खलु, तत् परिभाषासूत्रम् इति कथ्यते। यत्र नियमः नास्ति तत्र किञ्चित् सूत्रं नियमनं करोति चेत् तत् परिभाषासूत्रम् इति कथ्यते इति। एवमेव यत् सूत्रं पुनः किमपि स्वतन्त्ररूपेण विदधाति कार्यं, तत् सूत्रं विधिसूत्रम् इति कथ्यते। एवमेव यत् सूत्रं केनचित् प्राप्तौ सत्यां किमपि विधत्ते, तत् सूत्रं नियमसूत्रम् इति। अर्थात् पूर्वमेव कार्यं विधत्ते सूत्रं, किञ्चित् सूत्रं, तदेव कार्यं पुनः अन्येन सूत्रेण किमपि विधत्ते चेत् तत् नियमसूत्रम् इति कथ्यते। नियमसूत्रम् इति। एवमेव येन सूत्रेण कश्चन धर्मः कुत्रचित् आरोप्यते चेत् तत् सूत्रं, तादृशसूत्रम् अतिदेशसूत्रम् इति कथ्यते। एवं यस्य सूत्रस्य उत्तरसूत्रजालेषु सर्वत्र अनुवृत्तिः भवति चेत् तत् सूत्रम् अधिकारसूत्रम् इति कथ्यते इत्यभिप्रायः। एवम् अवगतं वा? अत्र पुनः अयं प्रश्नः उदेति। अत्र सर्वत्रापि ऐ उण् ऋळ् ऋक् इत्यादीनि सूत्राणि निर्दिष्टानि वर्तन्ते। तत्र वयं पृच्छामः, भोः एतानि सूत्राणि कुत्र अन्तर्भवन्ति इति। किं संज्ञासूत्रम् अर्थात् षड्विधं सूत्रलक्षणम् इत्युक्तं वर्तते। तत्र षड्विधं सूत्रमुच्यते। तत्र संज्ञा च परिभाषा च। किम् इदम् एतानि सूत्राणि संज्ञाविधायकानि सूत्राणि उत परिभाषासूत्राणि उत विधिसूत्राणि अथवा अतिदेशसूत्राणि अधिकारसूत्राणि वा नियमसूत्राणि वा इति तत्र कानि एतानि सूत्राणि इति प्रश्नः उदेति। तत्र यद्यपि तत्र एवं वैयाकरणाः एवं मन्यन्ते संज्ञासूत्राणि एव इति कथयन्ति। तत्कथं तत्र संज्ञा कुत्र विधत्ते इति चेत् वृत्तिपरिच्छेदकत्वेन अस्य संज्ञासूत्रत्वं वर्तते इति। अर्थात् वृत्तिपरिच्छेदकत्वं नाम शक्तिनियामकत्वम् इत्यर्थः। शक्तिनियामकत्वम् अर्थात् अण् इति कश्चन प्रत्याहारः भवति। इदानीं
ऐ उण् आ इ उ ऋ लृ इत्यादि क्रमेण एते वर्णाः प्रत्येतव्याः। अर्थात् एवञ्च एतानि साक्षात् शक्तिग्राहकाणि न भवन्ति, न संज्ञासूत्राणि इत्यपि। तथापि आदिरन्त्येन सहेता इति सूत्रेण सह एकवाक्यतया येषां सूत्राणां वृत्तिपरिच्छेदकत्वम् अर्थात् शक्तिनियामकत्वं भवति इति संज्ञासूत्रत्वम् अस्य भवति। कथमित्युक्ते अण् इति तत्र आदिरन्त्येन सूत्रेण प्रत्याहारः क्रियते आदिरन्त्येन। तथा च अण् इत्यादि अन्त्येन इता सहितः आदिः इत्युक्तत्वात् अण् इत्युक्ते आ इ उ एतेषां वर्णानां संज्ञा इति ज्ञायते। तथा च एतादृशज्ञापनम् अस्य सूत्रस्य वर्तते, एतेषां सूत्राणां वर्तते इति कृत्वा एतानि सूत्राणि संज्ञासूत्राणि इत्येव कथयन्ति। तथा च संज्ञासूत्रेषु अन्तर्भवन्ति एतानि सूत्राणि इत्यभिप्रायः। अवगतं वा? किं न ज्ञातं वा? प्रथमतः अयं प्रश्नः अवगतः वा? संज्ञासूत्रं कथमिति चेत् तत्र ऐ उण् ऋ लृक् इत्यादि सूत्राणि सन्ति। एतेषां प्रयोजनं किं वर्तते अग्रे कथयिष्यति। अग्रे आदिरन्त्येन इत्यादि सूत्रेण अण् इत्यादि संज्ञासिद्धिः एव प्रयोजनम् इति। तथा च अण् इत्यादि संज्ञासिद्धिः नाम साक्षात् एतानि सूत्राणि अण् इत्यादि संज्ञाविधायकानि सूत्राणि न भवन्ति। तथापि ऐ उण् इत्यादि सूत्राणां सत्वे एव आदिरन्त्येन इति सूत्रेण संज्ञां वक्तुं शक्यते। एवं खलु? तथा च आदिरन्त्येन इति सूत्रस्य सहायेन एतानि सूत्राणि अपि संज्ञाविधायकसूत्राणि इति कथयन्ति। अवगतं वा? अवगतम्। एवञ्च अत्र भवतु। अनन्तरं प्रश्नः भवति ऐ उण् ऋ लृक् इत्यादि सूत्राणां संज्ञासूत्रत्वं वर्तते इति परिज्ञातवन्तौ भवन्तौ। अत्र भवन्तः लघुकौमुदी ग्रन्थं पूर्वतनकक्षायां पठितवन्तौ भवन्तौ इति कृत्वा अस्मिन् विषये प्रश्नः उदेति इति मत्वा अहं पाठयामि इदानीं। तत्र सन्धिविधायकसूत्राणि कानि इति ज्ञातवन्तौ भवन्तः। तत्र एवं प्रश्नः भवति ऐ उण् इत्यत्र ऐ उण् इत्यस्ति, ऐ उण् इत्यत्र अ प्लस् इ इत्यस्ति, अनन्तरम् उण् इत्यत्र उकारः वर्तते। इत्यादि स्थलेषु अकारस्य परे इकारः वर्तते इति कृत्वा आद्गुणः इति सूत्रेण गुणादेशे सति ये उण् इति स्यात्। ये उण् इत्यवस्थायां पुनः एकारस्य एचो यवायावः इति सूत्रेण अयादेशः अपि स्यात्। एवम् अवगम्यते? एवम् अयादेशः अपि स्यात्। तथा च किमर्थम् अत्र सन्धिकार्यं न दृश्यते? अवगतं वा? एवं सन्धिकार्यम् अत्र कर्तुं शक्नुमः खलु? तथा च अत्र सन्धिकार्यं किमर्थं न कृतवन्तः? महर्षि पाणिनिः अपि किमर्थं न कृतवान्? एवं तथा च अत्र सन्धिकार्यं कर्तव्यमेव खलु? कुतः इत्युक्ते यत्र यत्र सन्धिकार्यं कर्तव्यम् इत्युक्ते यत्र संहिता भवति तत्र सर्वत्रापि सन्धिकार्यं कर्तव्यमेव। परसन्निकर्षः संहिता इति। एवं खलु? संहिता संज्ञाविधायकं सूत्रं जानन्ति खलु? तथा च संहिता यत्र भवति तत्र सन्धिकार्यं कर्तव्यमेव इति।
परन्तु अत्र एवं समाधानं भवति, भोः अस्माभिः अत्र संहितायाः विवक्षा न कृता वर्तते। संहिता विवक्षा न कृता। संहितायाः अविवक्षया अत्र सन्धिकार्यं न भवति इति। भोः भवता विवक्षा कृता चेत् सन्धिकार्यं भवति, न कृता चेत् सन्धिकार्यं न भवति इत्यत्र किं नियामकं किं वर्तते तत्र इति चेत् तत्र एका कारिका वर्तते। का सा कारिका इत्युक्ते संहितैकपदे नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते इति। संहितैकपदे नित्या अर्थात् पदे अर्थात् इदं प्रसिद्धं वचनं वर्तते। पदे अर्थात् रामेण इति भवति। राम इन इत्यवस्थायाम् एकपदे एवमेव पर्यगच्छत् इत्यादौ धातूपसर्गस्थले अर्थात् रामेण इत्यत्र राम इन इत्यवस्थायां तत्र सन्धिः भवत्येव एकपदत्वात्। तथा संहिता एकपदे नित्या तत्र नित्यतया, परन्तु तत्र संहिता न विवक्षा कृता वर्तते इति कृत्वा राम इन इति प्रयोगः नास्ति, रामेण इत्येव प्रयोगः कर्तव्यः। एवमेव नित्या धातूपसर्गयोः धातूनाम् एवं उपसर्गयोश्च परि अगच्छत् इत्यस्ति। तत्रापि यण्सन्धिः भवत्येव, पर्यगच्छत् इति भवति। धातूपसर्गयोः स्थले अपि नित्यतया संहिता तत्र विवक्षणीया एव भवति। एवमेव समासे अपि, समासे वाप्याम् अश्वः वाप्यश्वः इति भवति। वाप्याम् अश्वः इत्यवस्थायां वाप्याम् इत्यत्र विद्यमान सप्तम्याः लुग् भवति। लुग् यदा भवति तदा वापी अश्वः इत्यवस्थायां तत्र यण्सन्धिः भवत्येव। कुतः? समासस्थले अपि नित्या, तथा च तत्र नित्यतया कार्यम् अर्थात् सन्धिकार्यं कर्तव्यं, परन्तु वाक्ये सा विवक्षाम् अपेक्षते। वाक्ये यदि अस्माभिः वाक्यप्रयोगः क्रियते चेत् तत्र सन्धिः भवितव्या एव इति नियमः नास्ति। सन्धिः भवितव्या एव इति। इदानीं वेदेशः अत्र आगच्छति इति वदाम्यहं। वेदेशः अत्र आगच्छति इति यदि वदामि तदा यद्यपि तत्र वेदेशः इत्यत्र ऋत्वं वर्तते, तस्य उत्वम् आगत्य वेदेशोऽत्र आगच्छति इति पूर्वरूपे सति वेदेशोऽत्र इति वक्तव्यं। परन्तु इदं मदीयं वाक्यं वर्तते। मदीयवाक्ये यदि अहं संहितां विवक्षां करोमि चेत् तदा वेदेशोऽत्र आगच्छति इति वदामि। यदा तु संहितायाः विवक्षां न करोमि तदा तावत् तत्र किं भवति? वेदेशः अत्र आगच्छति इत्यपि वक्तुं पारयामि अहम्। एवम् अवगतं वा भोः? अवगतं खलु? आम्, भवतु। तथा च अत्र प्रकृते इदानीं पश्यामः, अत्र संहिताभावात्, संहितायाः अभावात् अत्र किं न भवति? अत्र एतम् अर्थात् सन्धिकार्यं न भवति इति। कुतः इत्युक्ते अत्र संहिता एव नास्ति इति एकम् उत्तरं भवति, एकः उत्तरः। परन्तु तत्र अपरमपि कारणं वक्तुं शक्नुमः वयं। किमिति चेत् इदानीम् उदाहरणार्थं इको यणचि इत्यस्ति सूत्रम्। इको यणचि इति संहितैकपदे नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते। वाक्ये तु सा विवक्षाम् अपेक्षते। एवम् अवगतम्? सूत्रेऽपि अस्माकं वाक्यमिदम् इति कृत्वा तत्र एवं समाधानं वक्तुं शक्यते इति अभिप्रायः। अर्थात् अत्र संहितायाः विवक्षा न कृता इति।
परन्तु इदं वाक्यमेव न भवति। कुतः? पूर्वोक्तरीत्या एतानि वेदवाक्यानि इत्युक्तवन्तः। तत्र विवक्षा अस्माकं भवति वा वेदवाक्ये? नैव। तथा च तत्र विवक्षा अस्माकं न भवति। अतः कथमत्र सन्धिकार्यं न कुर्वन्ति इति चेत् भोः एवं वक्ति सौत्रत्वात् इति। सौत्रत्वात् इत्युक्ते इदानीं यत्र कुत्रापि एवमपि करोति। इदानीम् उदाहरणार्थं वदाम्यहम्। अत्र ऊकालोज्झ्रस्वदीर्घप्लुतः इत्यस्ति। एवम् ऊकालोज्झ्रस्वदीर्घप्लुतः इति। तत्र ह्रस्वदीर्घप्लुतः इत्यस्य विग्रहवाक्यं कथं भवति? नैव, नाहं तत् पृष्टवान्। उश्च ऊकालः इत्यस्य न, ह्रस्वदीर्घप्लुतः इत्यस्य विग्रहवाक्यं कथं भवति इति। समस्तं पदं खलु तत्? समस्तं पदं चेत् तस्य विग्रहवाक्यं वदतु। प्लुताः इति खलु भवितव्यः। द्वन्द्वसमासस्य आश्रयणे तावत् तत्र बहुवचनम् आयाति। तथा च ह्रस्वदीर्घप्लुताः इति वक्तव्यं। परन्तु सूत्रे तथा निर्दिष्टवान् वा महर्षिः पाणिनिः? निर्दिष्टवान् वा? नैव। तत्र एकवचनम् एव तथा सः आश्रितवान्, ह्रस्वदीर्घप्लुतः इति। तत् कथं सङ्गच्छते? भवतु। नैव, तत्र अ इत्यत्र तावत् न भवत्येव। कुतः इत्युक्ते तत्र अ इति षष्ट्यन्तं पदं वर्तते, अस्य अह इति प्रथमान्तं पदं वर्तते। एवं तत्र षष्टिलुप्तः वर्तते, षष्टिलुप्तः। अतः तस्य लोपस्य तत्र असिद्धत्वात् तत्र न भवति। परन्तु ह्रस्वदीर्घप्लुतः इत्यत्र तु कर्तुं शक्यते खलु? प्लुताः इति वक्तव्यं। तथापि तथा नोक्तवान्। किमर्थम् इति चेत् तत्र भोः समाहारद्वन्द्वस्य आश्रयणं कृतवान् इति। समाहारद्वन्द्वः नाम तत्र एवं कर्तव्यं समासः एवं कर्तव्यः भवति। ह्रस्वश्च दीर्घश्च प्लुतश्च एतेषां समाहारः इति। यदा तु समाहारद्वन्द्वस्य आश्रयणं कुर्मः तदा तत्र नपुंसकेन भाव्यं, ह्रस्वदीर्घप्लुतम् इति भाव्यं समाहारद्वन्द्वे सति। परन्तु तत्र पुल्लिङ्गः वर्तते, तत् कथं सङ्गच्छते इति प्रश्ने तत्र उत्तरम् एवं भवति, सौत्रत्वात् पुंस्त्वम् इति। अर्थात् महर्षिपाणिनिः एवं प्रयोगं कृतवान् तावदेव। तत्र प्रश्नं कर्तुं न शक्नुमः, न पारयामः वयं। सः महर्षिः वर्तते। महर्षिः नाम वेदद्रष्टा सः। एवमेव वेदवत् एतानि सूत्राणि दृष्टानि वर्तन्ते, ऐवुण् इत्यादि सूत्राणि। तथा च तत्र सन्धिः न भवति एव, वेदतुल्यत्वात् इति अभिप्रायः। एवम् अवगतं वा? आम् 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 आम्। स्वतन्त्र इच्छस्य मुनेः नियोग पर्यनियोग अनर्हत्वम् इति कश्चन नियमः। जानन्ति खलु? भवतु। तथा च अत्र ऐवुण् इत्यादिषु तत्र अयं सन्धिकार्यं न भवति इत्यपि समाधानं वक्तुं शक्नुमः इत्यभिप्रायः। अपि च एवमपि वक्तुं शक्यते, अत्र चादिगणे पठितत्वात्, चादिगणे अर्थात् अ इ उ इत्यादि वर्णानामपि चादिगणे पठितत्वात् तेषां निपातसंज्ञा विद्यते। उत्तरत्र निपात एका जनाङ् इति वक्ति सूत्रं। निपात एकः अच निपातसंज्ञः भवति इति। तथा च यत्र निपातसंज्ञा भवति तत्र किं भवति?
सन्धिकार्यं न भवति, प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञायां पृथक् प्रगृह्या अचिनित्यम् इति प्रकृतिभावः अपि भवति। एवमपि समाधानं वक्तुं पारयामः। एवम् अवगतं वा? आम्, चादिगणे नाम तत्र अव्ययप्रकरणे आगच्छति चादिगणः इति। चा, अपि, तु इत्यादि अव्ययानि सन्ति। एतेषाम् एकत्र समुदायं स्वीकृत्य गणपाठं करोति महर्षि पाणिनिः। तत्र अकारस्यापि इकारस्यापि उकारस्यापि चादिगणे पाठः वर्तते। तथा च आ इ उ एतेषां वर्णानां तत्र पाठसत्वात् तेषामपि निपात इति संज्ञा वर्तते। निपातसंज्ञायां सत्यां किं भवति? प्रगृह्यसंज्ञा भवति। तथा च प्रगृह्यसंज्ञायां सत्यां किं भवति? तत्र प्रकृतिभावः भवति, अर्थात् सन्धिकार्यं न भवति इत्यभिप्रायः। अवगतं वा? तत्र अग्रे आगच्छति तत्सर्वमपि। निपातसंज्ञा कस्य भवति, प्रगृह्यसंज्ञा कस्य भवति इत्यादि तत्र भवन्तौ लघुसिद्धान्तकौमुद्यां पठितवन्तौ इति मत्वा अहम् एवमेव संक्षेपेण उक्त्वा गच्छामि अहम्। एवम् अवगतं वा? भवतु। अनन्तरम् अयं प्रश्नः भवति, मास्तु एतावदलम् इति माहेश्वराणि सूत्राणि अणादिसंज्ञार्थानि इति। एतेषां सूत्राणां प्रयोजनं किं वर्तते? किमर्थम् एतानि सूत्राणि सूत्रजालानि उक्तानि इति प्रश्ने अणादिसंज्ञार्थानि इति, अर्थात् अण् इत्यादि संज्ञासिद्धिः एव प्रयोजनं वर्तते अस्य एतेषां सूत्राणां। तथा च अण् इत्यादि संज्ञा तावत् उत्तरत्र आदिरन्त्येन इति सूत्रेण भवति तत्र अण् इत्यादि संज्ञा। तथा च तत्र किं भवति इदानीं अणादिसंज्ञार्थानि येषाम् अन्त्या इतः इत्यस्ति। येषाम् अन्त्या इतः अर्थात् एतेषु सूत्रजालेषु विद्यमानः अन्तिमः वर्णः इत्संज्ञां प्राप्नोति इति। इत्संज्ञां प्राप्नोति। तथा च तत्र इत्संज्ञा भवति इति। तत्र इत्संज्ञा भवति इत्युक्तवन्तः, परन्तु इत्संज्ञा भवति चेत् किमर्थम् उक्तवन्तः? इत्संज्ञायां सत्यं लोपः भवति। तथा च किमर्थम् उक्तवन्तः इत्युक्ते अणु इत्यादि संज्ञासिद्धिः एव प्रयोजनं वर्तते, तदर्थम् उक्तवन्तः। परन्तु अत्र अयं प्रश्नः उदेति इदानीम् अस्माकं व्याकरणशास्त्रे तावत् वयं वैयाकरणाः एवम् अङ्गीकुर्मः। इदानीं व्याकरणशास्त्रं भवन्तौ अपि अध्ययनं कुर्वन्तौ स्तः। अतः भवन्तावपि इदानीं वैयाकरणौ एवं खलु? अतः अस्माकं मते एवम् अङ्गीकारः कृतः वर्तते, मुनित्रयोक्तान्येव प्रमाणानि इति। अर्थात् मुनित्रयवाक्यानि एव अस्माकं प्रमाणं भवति, नान्येषां। तथा च अत्र एवं कथितवान् येषाम् अन्त्या इतः इति तु कः उक्तवान्? भट्टोजिदीक्षितमहोदयः उक्तवान्। परन्तु भट्टोजिदीक्षितमहोदयः मुनित्रयेषु नान्तर्भवति सः, एवं खलु? मुनित्रयेषु अन्तर्भवति वा? न अन्तर्भवति। तथा च तत्र अनन्तर्भूतत्वात् तदुक्तवाक्यं कथम् अस्माकं प्रमाणं भवति इति प्रश्ने तत्र वक्ति भट्टोजिदीक्षितमहोदयः, भोः न मया इदमुक्तं वाक्यम् अपितु महर्षि पाणिनिना एव उक्तं वर्तते, तदेव मया अनूदितं वर्तते इति। कुत्र भोः सः महर्षि पाणिनिः उक्तवान् इत्युक्ते तत्र वक्ति हलन्त्यम् इति। हलन्त्यम् अस्य सूत्रस्य अयम् अभिप्रायः। हल् इति हलन्त्य उपदेशे अन्त्यं हल् इत् स्यात् इति, एवं खलु अर्थः वर्तते? उपदेशे अन्त्यं हल् इत् स्यात् इत्यर्थः। तथा च उपदेशे इति
सूत्रान्तराद् अनुवृत्तिः क्रियते अर्थात् उपदेशे अजनुनासिक इति सूत्रेण उपदेशे इति पदद्वयम् अनुवृत्तं वर्तते तथा च सूत्रार्थः एवं भवति उपदेशे अन्त्यं हल इत्स्यात् इति उपदेशे अन्त्यं हल अर्थात् उपदेशे विद्यमान अन्तिमः हल् वर्णः इत्संज्ञां प्राप्नोति इत्यभिप्रायः एवम् अवगतं वा आम् भवतु एवं सूत्रार्थः फलितः भवति अनन्तरम् इदं सूत्रं व्याख्यानसूत्रं वर्तते अतः अद्य पाठं कर्तुं न पारयामि श्वः करोमि यदि शक्यते चेत् अद्य